कर्त्रे आयुरारोग्यदायिने। हर्षवल्ली निवासाय सूर्यदेवं तव सुप्रभातम्। उत्तिष्ठोत्तिष्ठ चायेश उत्तिष्ठ उषयोज्ज्वल उत्तिष्ठ पद्मिनी कान्त लोकानां मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारेः सव्वेतराक्षी परितोषिणि पद्मनीड्ये नाधानुबद्ध भुवनावनबद्ध दीक्षे प्रत्यक्ष दैवतरमे तव सुप्रभातम्। छाये किलाश्रित वरप्रद कल्पकल्पे विश्वाप्तधाम निलयामल दिव्यभासे आयाहि शीघ्रमघनाशिनि संश्रितानां श्रीसूर्यदैवतरमे तव सुप्रभातम्। प्रेम्णा वरळपति पुरस्कृतिमश्नुवाने नौमाब्जराग सहजन्म मनोज्ञकान्त्या शोभां विदायिनि भूषे गगने पृथिव्यां प्रत्यक्ष दैवतरमे तव सुप्रभातम्। कृष्णाग्रजेन जगति परिरक्षणार्थम् संस्थापितोऽत्र दिविषद्गणसेव्य देशे छायाब्जिनी सह सहचर्युषया सनाथ श्रीहर्षवल्यधिपते तव सुप्रभातम्। इन्द्रादिनिर्जरवराः सहितावरोधाः सन्तान पुष्प विलसत्कर सम्पुटास्ते त्वद्धर्मनोत्सव कुतूहल चेतसश्च श्रीसूर्यदैवत विभो तव सुप्रभातम्। तारं विरौति गृह कुक्कुटमण्डलीयम् पारावताः कलवरं कलयन्ति फाल्याम् केळी सुकामलय मारुतमालपन्ती प्रत्यक्ष दैवत विभो तव सुप्रभातम्।